ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डिचण्डमुण्डविनाशिनी। ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डमुण्डविनाशिनी। नमस्ते कालिके कालमहाभयनिवासिनी। शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीम्। ऐं ह्रीं क्लीं चामुण्डा ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काला महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगक्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमाला विभूषणां हरार्चिता हरिराध्यां नमामि हरवल्लभां। गौरी गुरुप्रियां गौर वर्णालङ्कृतभूषणां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्धविद्याधरेर्यतां मन्त्रसिद्धिप्रदां योनि सिद्धिदामिङ्गशोभितां। प्रणमामि महामाया दुर्गा दुर्गार्तिनाशिनीम् उग्रामुग्रमयीम् उग्रतातानैर्गरैर्यतां। नीलां नीलगलश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम्। आद्या माद्यगुरोराद्या माद्यनाथ स्प्रपूजितां। श्रीदुर्गा धनदाम्नपूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बालागणविभूषितां। शिवदूती शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवगणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्यां गुणवर्जितां। सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां। विद्यासिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं। महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनां देवीं लोहजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां मष्टादशभुजां शुभां। त्रिपुरेशी विश्वनाथां प्रियां विश्वेश्वरीं शिवां। अट्टहासप्रियां धूम्रविनाशिनीं। कमलां छिन्नभालांश्च मातङ्गीं सुरसुन्दरीं। षोडशं विजयां भीमां धूमाश्च बगलामुखीं। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां साम्राज्यं मन्त्रसिद्धये। इत्येव जम्बहारोहे स्तोत्रसिद्धिकरं परं। पठित्वा मोक्षमाप्नोति सत्यैवै गिरिनन्दिनीं। सत्यैवं गिरिनन्दनीम् ॐ नमयते। ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डिचण्डमुण्डविनाशिनी। ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डमुण्डविनाशिनी। नमस्ते कालिके कालमहाभयनिवासिनी। शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीम्। ऐं ह्रीं क्लीं चामुण्डा ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काला महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगक्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं।
करालां विकटां घोरां मुण्डमाला विभूषणां हरार्चिता हरिराध्यां नमामि हरवल्लभां गौरी गुरुप्रियां गौर वर्णालङ्कृतभूषणां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरेर्यतां मन्त्रसिद्धिप्रदां योनि सिद्धिदामिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गार्तिनाशिनीम् उग्रामुग्रमयीम् उग्रतातानैर्गरैर्यतां नीलां नीलगलश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ स्प्रपूजितां श्रीदुर्गा धनदाम्नपूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालागणविभूषितां शिवदूती शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवगणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यासिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोहजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशी विश्वनाथां प्रियां विश्वेश्वरीं शिवां अट्टहासप्रियां धूम्रविनाशिनीं कमलां छिन्नभालांश्च मातङ्गीं सुरसुन्दरीं षोडशं विजयां भीमां धूमाश्च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां साम्राज्यं मन्त्रसिद्धये इत्येव जम्बहारोहे स्तोत्रसिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यैवै गिरिनन्दिनीं सत्यैवं गिरिनन्दनीम् ॐ नम इति। ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डिचण्डमुण्डविनाशिनी। ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डमुण्डविनाशिनी। नमस्ते कालिके कालमहाभयनिवासिनी। शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीम्। ऐं ह्रीं क्लीं चामुण्डा। ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काला महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगक्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषणां हरार्चिता हरिराध्यां नमामि हरवल्लभां गौरी गुरुप्रियां गौर वर्णालङ्कृतभूषणां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरेर्यतां मन्त्रसिद्धिप्रदां योनि सिद्धिदामिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गार्तिनाशिनीम् उग्रामुग्रमयीम् उग्रतातानैर्गरैर्यतां नीलां नीलगलश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं
विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ स्प्रपूजितां श्रीदुर्गाधनदाम्नपूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालागणविभूषितां शिवदूती शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवगणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यासिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोहजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशी विश्वनाथां प्रियां विश्वेश्वरीं शिवां अट्टहासप्रियां धूम्रविनाशिनीं कमलां छिन्नभालांश्च मातङ्गीं सुरसुन्दरीं षोडशं विजयां भीमां धूमाश्च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां साम्राज्यं मन्त्रसिद्धये इत्येव जम्बहारोहे स्तोत्रसिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यैवै गिरिनन्दिनीं सत्यैवं गिरिनन्दनीम् ॐ नमः इति। ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डिचण्डमुण्डविनाशिनी। ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डमुण्डविनाशिनी। नमस्ते कालिके कालमहाभयनिवासिनी। शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीम्। ऐं ह्रीं क्लीं चामुण्डा। ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काला महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगक्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषणां हरार्चिता हरिराध्यां नमामि हरवल्लभां गौरी गुरुप्रियां गौरवर्णालङ्कृतभूषणां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरेर्यतां मन्त्रसिद्धिप्रदां योनि सिद्धिदामिङ्गशोभितां प्रणमामि महामायां दुर्गार्तिनाशिनीम् उग्रामुग्रमयीम् उग्रतातानैर्गरैर्यतां नीलां नीलगलश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ स्प्रपूजितां श्रीदुर्गाधनदाम्नपूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालागणविभूषितां शिवदूती शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवगणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यासिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं
महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोहजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां मष्टादशभुजां शुभां त्रिपुरेशी विश्वनाथां प्रियां विश्वेश्वरीं शिवां अट्टहासप्रियां धूम्रविनाशिनीं कमलां छिन्नभालांश्च मातङ्गीं सुरसुन्दरीं षोडशं विजयां भीमां धूमाश्च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां साम्राज्यं मन्त्रसिद्धये इत्येव जम्बहारोहे स्तोत्रसिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यैवै गिरिनन्दिनीं सत्यैवं गिरिनन्दनीम् ॐ नमः इति। ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डिचण्डमुण्डविनाशिनी। ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डमुण्डविनाशिनी। नमस्ते कालिके कालमहाभयनिवासिनी। शिवे रक्षजगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीम्। ऐं ह्रीं क्लीं चामुण्डा ऐं ह्रीं क्लीं नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काला महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगक्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषणां हरार्चिता हरिराध्यां नमामि हरवल्लभां गौरी गुरुप्रियां गौर वर्णालङ्कृतभूषणां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरेर्यतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामाया दुर्गा दुर्गार्तिनाशिनीम् उग्रामुग्रमयीम् उग्रतातानैर्गरैर्यतां नीलां नीलगलश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ प्रपूजितां श्रीदुर्गा धनदाम्नपूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालागणविभूषितां शिवदूती शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवगणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यासिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोहजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां मष्टादशभुजां शुभां त्रिपुरेशी विश्वनाथां प्रियां विश्वेश्वरीं शिवां अट्टहासप्रियां धूम्रविनाशिनीं कमलां छिन्नभालांश्च मातङ्गीं सुरसुन्दरीं षोडशं विजयां भीमां धूमाश्च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां साम्राज्यं मन्त्रसिद्धये इत्येव जम्बहारोहे
स्तोत्रसिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यवै गिरिनन्दिनीं सत्येवं गिरिनन्दनीम् ॐ नमः इति।